श्रीगणेशमानसपूजास्तोत्र वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणादिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायाम् योगीन्द्रमानससरोरुहहंसविकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमेदुदितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यः तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम् आचूर्णमाचरणमप्यभिषिच्य तीर्थे आलोक्यमन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनास्तु चुलीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमधुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैस्ततैश्च पुष्पैः पामरचयन्नमरसिंहतसेव्यमानम् आराध्भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धमरितान् शिवसूनवेते आज्जल्प्लुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सनमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपरिनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्यकलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानम् वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्ता इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः
कैवल्यसौधमचिरादनुवीक्ष्यते सः श्रीमहागणपतिस्तोत्र योगं योगविदां विधूतविविध व्यासङ्गशुद्धाशय प्रादुर्भूतसुधारसप्रिस्रमर ध्यानास्पदाध्यासिनाम् आनन्दप्लवमानबोधमधुरा मोदच्छटा मेदुरम् तं भूमानमुपास्महे पणिरतं दन्तावलास्यात्मना तारश्रीपरशक्तिकामवसुधा रूपानुगम्यमविदुस् तस्मै स्ताप्ततप्रणतिर्गणाधिपतये यो रागिणाभ्यर्थ्यते आमन्त्र्य प्रथमं वरेति वरदे त्यार्तेन सर्वं जनं स्वामिनमेव शमानयेति सततं स्वाहादिभिः पूजितः कल्लोलाञ्चलचुम्बिताम्बुदतता विक्षुद्रवाम्भोनिधौ द्वीपे रत्नमये सुरद्रुमवना मोदेकमेदस्विनी मूले कल्पतरोर्महामणिमये पीठेक्षराम्भोरुहे षट्कोणाकलितत्रिकोणरचना शतकर्णिके मुं भजे चक्रप्रासरसालकार्मुकगदा सद्बीजपूरद्विज विह्यग्रोत्पलपाशपङ्कजकरं शुण्डाग्रजाग्रदघटम् आश्लिष्टं प्रियया सरोजकरया रतनस्फुरदभूषया माणिक्यप्रतिमं महागणपतिं विश्वेशमाशास्महे दानाम्भः परिमेदुरप्रसृमर व्यालं विरोलम्बभृत सिन्दूरारुणगण्डमण्डलयुग व्याजात् प्रशस्तिद्वयम् त्रैलोक्येष्टविधानवर्णसुभगं यः पदमरागोपमं धत्ते स श्रियतमातनोतु सततं देवो गणानां पतिः भ्राम्यन्मन्द्रघूर्णना परवश क्षीराब्धिविचिच्छटा सच्छायाश्चलचामरव्यतिकर श्रीगर्वसर्वङ्कषा दिक्कान्ता घनसारचन्दनरसा सारहस्रयन्तां मनः स्वच्छन्दप्रसरप्रलिप्तवियतो हेरम्बदन्तत्विषः मुक्ताजालकरं वितप्रविकसन् माणिक्यपुञ्जच्छटा कान्तः कम्बुकदम्बचुम्बितघनां भोजप्रवालोपमाः ज्योत्स्नापूरतरङ्गमन्थरतरत सन्ध्यावयस्याश्चिरं हेरम्बस्य जयन्ति दन्तिकिरणा कीर्णः शरीरत्विषः शुण्डाग्राकलितेन हेमकलशेन नावर्जितेन चरन् नानारत्नचयेन साधकजनान् सम्भावयन् कोटिशः दानामोदविनोदलुब्धमधुपा प्रोत्सारणाविर्भवत कर्णान्दोलनखेलनो विजयते देवो गणग्रामणीः हेरम्बं प्रणमामि यस्य पुरतः शाण्डिल्यमूले श्रिया बिभ्रत्याम्बुरुहे समं मधुरिपुस्ते शङ्खचक्रे वहन्यग्रोधस्य तले सहाद्रिसुतया शम्भुस्तथा दक्षिणे बिभ्राणः परशुं त्रिशूलमितया पाशाङ्कुशाभ्यां सह पश्चात्पिप्पलमाश्रितो रतिपतिर्देवस्य रत्योत्पले बिभ्रत्या सममेक्षवं धनुरिषून्
पौष्पान् वहन् पञ्च च वामे चक्रगदाधरः स भगवान् क्रोडः प्रियङ्गोस्तले हस्तोदच्छुकशालिमञ्जरिकया देव्याधरण्या सह षट्कोणास्त्रिषुषष्टुसङ्गजमुखाः पाशाङ्कुशाभीवरान् बिभ्राणः प्रमदासकः प्रथमः शोणाश्मपुञ्जत्विषः आमोदः पुरतः प्रमोदसुमुखौ तं चाभितो दुर्मुखः पश्चात्पार्श्वगतोऽस्य विघ्न इति यो विघ्नकर्तेति च आमोदादिगणेश्वर प्रियतमास्तत्रैव नित्यं स्थिताः कान्ताश्लेषरसज्ञमन्थरदृशः सिद्धिः समृद्धिस्ततः कान्तिर्यामदनावतीत्यपि तथा कल्पेषु या गीयते सान्यायापि मदद्रवा पदपरा द्राविण्यमुः पूजिताः आश्लिष्टौ वसुधेत्यथो वसुमती ताभ्यां सितालोहितौ वर्षन्तौ वसुपार्श्वयोर्विलससस्तौ शङ्खपदमौ निधि अङ्गान्यान्वथ मातरश्च परितः शक्रादयोब्जाश्रया स्तब्धा ह्येः कुलिशादयः परिपतत् कालानलज्योतिषः इत्थं विष्णुशिवादितत्त्वतनवे श्रीवक्रतुण्डाय हुं काराक्षिप्तसमस्तदैत्यपृतना व्राताय दीप्तत्विषे आनन्दैकरसावबोधधरी विध्वस्तसर्वोर्मये सर्वत्र प्रथमानुमुग्धमहसे तस्मै परस्मै नमः सेवा हेवा कि देवासुरनरनिकर स्वारकोटिरकोटि काटिव्याटिकमानद्युमणिमस मणिश्रोणिभावेणिकानां राजन्नीराजनश्रे सखचरणनख द्योतविद्योतमानः श्रेयः स्थेयः सदेयान् मम विमलदृशो बन्धुरं सिन्धुरास्यः एतेन प्रकटरहस्यमन्त्रमाला गर्भेण स्फुटतरसंविदास्तवेन यः स्तौति प्रचुरतं महागणेशं तस्येयं भवति वंशवदात्रिलोकी श्रीप्रदोषस्तोत्रम् सायंकाले त्वया दृष्टं शिवलिंगं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूतव तदिदं पुण्यमुत्कृष्टं तत्प्रभावात्तविदृशी मतिर्युक्तान सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभम् शिवलिंगार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिंगं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्ठो न प्रवर्तते एतादृशं महाभाग्यमधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयो नीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मना त्रिपुण्डधारकं तावन्न कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके
न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिसादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्न समाश्रयः एतादृशेन दुष्टेन प्रदोषे देवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नेर्बहुभिर्नित्यं कुरु शङ्करपूजनं वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योह जातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणादिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायां योगीन्द्रमानससरोरुहहंसविकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमेदुदितान्तरालं रतनासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यः तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम् आचूर्णमाचरणमप्यभिषिच्य तीर्थे आलोक्यमन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनास्तु चुलीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरिततैश्च पुष्पैः पामरचयन्नमरसिंहतसेव्यमानम् आराध्भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धमरितान् शिवसूनवेते आज्जल्प्लुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यन्यवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि
आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्म नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपरिनिवहांश्च समर्पयामि स्वामिन गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्यकलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्ता इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः। श्रीमहागणपते स्तोत्र। योगं योगविदां विधूत विविध व्यासंगशुद्धाशय प्रादुर्भूत सुधारस प्रस्रमर ध्यानास्पदाध्यासिनाम् आनन्दप्लवमानबोधमधुरा मोदच्छटा मेदुरं तं भूमानमुपास्महे पणिरतं दन्तावलास्यात्मना तारश्रीपरशक्तिकामवसुधा रूपानुगम्यमविदुस् तस्मै स्ताप्ततप्रणतिर्गणाधिपतये यो रागिणाभ्यर्थ्यते आमन्त्र्य प्रथमं वरेति वरदे त्यार्तेन सर्वं जनं स्वामिनमेव शमानयेति सततं स्वाहादिभिः पूजितः कल्लोलाञ्चलचुम्बिताम्बुदतता विक्षुद्रवाम्भोनिधौ द्वीपे रत्नमये सुरद्रुमवना मोदेकमेदस्विनी मूले कल्पतरोर्महामणिमये पीठेक्षराम्भोरुहे षट्कोणाकलितत्रिकोणरचना शतकर्णिके मुं भजे चक्रप्रासरसालकार्मुकगदा सद्बीजपूरद्विज विह्यग्रोत्पलपाशपङ्कजकरं शुण्डाग्रजाग्रदघटम् आश्लिष्टं प्रियया सरोजकरया रतनस्फुरदभूषया माणिक्यप्रतिमं महागणपतिं विश्वेशमाशास्महे दानाम्भः परिमेदुरा प्रसृमर व्यालं विरोलम्बभृत सिन्दूरारुणगण्डमण्डलयुग व्याजात् प्रशस्तिद्वयं त्रैलोक्येष्टविधानवर्णसुभगं यः पदमरागोपमं धत्ते सश्रियतमातनोतु सततं देवो गणानां पतिः भ्राम्यन्मन्द्रघूर्णनापरवश क्षीराब्धिविचिच्छटा सच्छायाश्चलचामरव्यतिकर श्रीगर्वसर्वङ्कषा दिक्कान्ताघनसारचन्दनरसा सारहस्रयन्तां मनः स्वच्छन्दप्रसरप्रलिप्तवियतो हेरम्बदन्तत्विषः मुक्ताजालकरं वितप्रविकसन् माणिक्यपुञ्जच्छटा कान्तः कम्बुकदम्बचुम्बितघनां भोजप्रवालोपमाः ज्योत्स्नापूरतरङ्गमन्थरतरत सन्ध्यावयस्याश्चिरं
हेरम्बस्य जयन्ति दन्तिकिरणा कीर्णः शरीरत्विषः शुण्डाग्राकलितेन हेमकलशेन नावर्जितेन चरन् नानारत्नचयेन साधकजनान् सम्भावयन् कोटिशः दानामोदविनोदलुब्धमधुपा प्रोत्सारणाविर्भवत कर्णान्दोलनखेलनो विजयते देवो गणग्रामणीः हेरम्बं प्रणमामि यस्य पुरतः शाण्डिल्यमूले श्रिया बिभ्रत्याम्बुरुहे समं मधुरिपुस्ते शङ्खचक्रे वहन्यग्रोधस्य तले सहाद्रिसुतया शम्भुस्तथा दक्षिणे बिभ्राणः परशुं त्रिशूलमितया पाशाङ्कुशाभ्यां सह पश्चात्पिप्पलमाश्रितो रतिपतिर्देवस्य रत्योत्पले बिभ्रत्या सममेक्षवं धनुरिषून् पौष्पान् वहन् पञ्च च वामे चक्रगदाधरः स भगवान् क्रोडः प्रियङ्गोस्तले हस्तोदच्छुकशालिमञ्जरिकया देव्याधरण्या सह षट्कोणास्त्रिषुषष्टुसङ्गजमुखाः पाशाङ्कुशाभीवरान् बिभ्राणः प्रमदासखः प्रथमः शोणाश्मपुञ्जत्विषः आमोदः पुरतः प्रमोदसुमुखौ तं चाभितो दुर्मुखः पश्चात्पार्श्वगतोऽस्य विघ्न इति यो विघ्न करतेति च आमोदादिगणेश्वर प्रियतमास्तत्रैव नित्यं स्थिताः कान्ताश्लेषरसज्ञमन्थरदृशः सिद्धिः समृद्धिस्ततः कान्तिर्यामदनावतीत्यपि तथा कल्पेषु या गीयते सान्यायापि मदद्रवा पदपरा द्राविण्यमुः पूजिताः आश्लिष्टौ वसुधेत्यथो वसुमती ताभ्यां सितालोहितौ वर्षन्तौ वसुपार्श्वयोर्विलससस्तौ शङ्खपदमौ निधि अङ्गान्यान्वथ मातरश्च परितः शक्रादयोब्जाश्रया स्तब्धा ह्येः कुलिशादयः परिपतत् कालानलज्योतिषः इत्थम विष्णुशिवादितत्त्वतनवे श्रीवक्रतुण्डाय हुं काराक्षिप्तसमस्तदैत्यपृतना व्राताय दीप्तत्विषे आनन्दैकरसावबोधधरी विध्वस्तसर्वोर्मये सर्वत्र प्रथमानुमुग्धमहसे तस्मै परस्मै नमः सेवा हेवाकि देवासुरनरनिकर स्वारकोटिरकोटि काटिव्याटिकमानद्युमणिमस मणिश्रोणिभावेणिकानां राजन्नीराजनश्रे सखचरणनख द्योतविद्योतमानः श्रेयः स्थेयः सदेयान् मम विमलदृशो बन्धुरं सिन्धुरास्यः एतेन प्रकटरहस्यमन्त्रमाला गर्भेण स्फुटतरसंविदास्तवेन यः स्तौति प्रचुरतं महागणेशं तस्येयं भवति वंशवदात्रिलोकी श्रीप्रदोषस्तोत्रम् सायंकाले त्वया दृष्टं शिवलिंगं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूतव तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवेदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभम्
शिवलिङ्गार्चनं दृष्ट्वा सायङ्काले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्ठो न प्रवर्तते एतादृशं महाभाग्यमधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयो नीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मना त्रिपुण्डधारकं तावन्न कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिसादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्न समाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरम् जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नेर्बहुभिर्नित्यं कुरु शङ्करपूजनम् वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयं प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणादिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायां योगीन्द्रमानससरोरुहहंसविकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकतावलिमे चकाभं मुक्तामणिप्रकरमे दुदितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम् आचूर्णमाचरणमप्यभिषिच्य तीर्थे आलोक्यमन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनास्तु चुलीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमीकृतचन्दनानि
दिव्यं दुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैस्ततैश्च पुष्पैः वामर्चयन्नमरसिंहतसेव्यमानम् आराध्भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्जल्प्लुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपरिनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्यकलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्ता इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्मभयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः श्रीमहागणपतिस्तोत्र योगं योगविदां विधूतविविध व्यासङ्गशुद्धाशय प्रादुर्भूतसुधारसप्रिस्रमर ध्यानास्पदाध्यासिनाम् आनन्दप्लवमानबोधमधुरा मोदच्छटा मेदुरं तं भूमानमुपास्महे पणिरतं दन्तावलास्यात्मना तारश्रीपरशक्तिकामवसुधा रूपानुगम्यं विदुस् तस्मै स्ताप्ततप्रणतिर्गणाधिपतये यो रागिणाभ्यर्थ्यते आमन्त्र्य प्रथमं वरेति वरदे त्यार्तेन सर्वं जनं स्वामिनमेव शमानयेति सततं स्वाहादिभिः पूजितः कल्लोलाञ्चलचुम्बिताम्बुदतता विक्षुद्रवाम्भोनिधौ द्वीपे रत्नमये सुरद्रुमवना मोदेकमेदस्विनी मूले कल्पतरोर्महामणिमये पीठेक्षराम्भोरुहे षट्कोणाकलितत्रिकोणरचना शतकर्णिके मुं भजे चक्रप्रासरसालकार्मुकगदा सद्बीजपूरद्विज विह्यग्रोत्पलपाशपङ्कजकरं शुण्डाग्रजाग्रदघटम् आश्लिष्टं प्रियया सरोजकरया रतनस्फुरदभूषया माणिक्यप्रतिमं महागणपतिं विश्वेशमाशास्महे दानाम्भः परिमेदुरप्रसृमर व्यालं विरोलं बभृत
सिन्दूरारुणगण्डमण्डलयुग व्याजात् प्रशस्तिद्वयम् त्रैलोक्येष्टविधानवर्णसुभगम् यः पदमरागोपमम् धत्ते स श्रियतमातनोतु सततम् देवो गणानां पतिः भ्राम्यन्मन्द्रघूर्णनापरवश क्षीराब्धिविचिच्छटा सच्छायाश्चलचामरव्यतिकर श्रीगर्वसर्वङ्कषा दिक्कान्ता घनसारचन्दनरसा सारहस्रयन्तां मनः स्वच्छन्दप्रसरप्रलिप्तवियतो हेरम्बदन्तत्विषः मुक्ताजालकरम्बितप्रविकसन् माणिक्यपुञ्जच्छटा कान्तः कम्बुकदम्बचुम्बितघनां भोजप्रवालोपमाः ज्योत्स्नापूरतरङ्गमन्थरतरत सन्ध्यावयस्याश्चिरम् हेरम्बस्य जयन्ति दन्तिकिरणा कीर्णः शरीरत्विषः शुण्डाग्राकलितेन हेमकलशेन नावर्जितेश्चरन् नानारत्नचयेन साधकजनान् सम्भावयन् कोटिशः दानामोदविनोदलुब्धमधुपा प्रोत्सारणाविर्भवत कर्णान्दोलनखेलनो विजयते देवो गणग्रामणीः हेरम्बं प्रणमामि यस्य पुरतः शाण्डिल्यमूले श्रिया बिभ्रत्याम्बुरुहे समं मधुरिपुस्ते शङ्खचक्रे वहन्यग्रोधस्य तले सहाद्रिसुतया शम्भुस्तथा दक्षिणे बिभ्राणः परशुं त्रिशूलमितया पाशाङ्कुशाभ्यां सह पश्चात्पिप्पलमाश्रितो रतिपतिर्देवस्य रत्योत्पले बिभ्रत्या सममेक्षवं धनुरिषून् पौष्पान् वहन् पञ्च च वामे चक्रगदाधरः स भगवान् क्रोडः प्रियङ्गोस्तले हस्तोदच्छुकशालिमञ्जरिकया देव्याधरण्या सह षट्कोणास्त्रिषुषष्टुसङ्गजमुखाः पाशाङ्कुशाभीवरान् बिभ्राणः प्रमदासखः प्रथुमः शोणाश्मपुञ्जत्विषः आमोदः पुरतः प्रमोदसुमुखौ तं चाभितो दुर्मुखः पश्चात्पार्श्वगतोऽस्य विघ्न इति यो विघ्नकर्तेति च आमोदादिगणेश्वरप्रियतमास्तत्रैव नित्यं स्थिताः कान्ताश्लेषरसज्ञमन्थरदृशः सिद्धिः समृद्धिस्ततः कान्तिर्यामदनावतीत्यपि तथा कल्पेषु या गीयते सान्यायापि मदद्रवा पदपरा द्राविण्यमुः पूजिताः आश्लिष्टौ वसुधेत्यथो वसुमती ताभ्यां सिता लोहितौ वर्षन्तौ वसुपार्श्वयोर्विलससस्तौ शङ्खपदमौ निधि अङ्गान्यान्वथ मातरश्च परितः शक्रादयोब्जाश्रया स्तब्धा ह्येः कुलिशादयः परिपतत् कालानलज्योतिषः इत्थं विष्णुशिवादितत्त्वतनवे श्रीवक्रतुण्डाय हुं काराक्षिप्तसमस्तदैत्यपृतना व्राताय दीप्तत्विषे आनन्दैकरसावबोधधरी विध्वस्तसर्वोर्मये सर्वत्र प्रथमानुमुग्धमहसे तस्मै परस्मै नमः सेवा हेवाकि देवासुरनरनिकर स्वारकोटिरकोटि
काटिव्याटिकमानद्युमणिमस मणिश्रोणिभावेणिकानां राजन्नीराजनश्री सखचरणनख द्योतविद्योतमानः श्रेयः स्थेयः सदेयान्मम विमलदृशो बन्धुरं सिन्धुरास्यः एतेन प्रकटरहस्यमन्त्रमाला गर्भेण स्फुटतरसंविदास्तवेन यः स्तौति प्रचुरतं महागणेशं तस्येयं भवति वंशवदात्रिलोकी। श्रीप्रदोषस्तोत्रम्। सायंकाले त्वया दृष्टं शिवलिंगं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूतव तदिदं पुण्यमुत्कृष्टं तत्प्रभावात्तवेदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभम्। शिवलिंगार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिंगं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्ठो न प्रवर्तते एतादृशं महाभाग्यमधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयो नीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मना त्रिपुण्डधारकं तावन्न कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिसादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्न समाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिंगम त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिंगम न दृष्टं चेत् सायंकाले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरम् जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नेर्बहुभिर्नित्यं कुरु शङ्करपूजनम्।